वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी चन्द्र सावित्री नमोलोकतः राशि राशेश्वरी त्वं च वृन्दावनवने वने पुष्टां गिरिजा च सर्ववने शतशृङ्गे च सुन्दरी पद्मावती पद्मावने भारती मावती वने वृन्दावने कदम्बमारातं देवी कदम्बकानने गजलक्ष्मी राजगृहे गृहलक्ष्मी गृहे गृहे देवता देवता सर्वे मुनयो मनवस्तथा गुरु ओम परमेश्वरस्य लिङ्गं च विद्यावन्तं यशस्विनं भ्रष्टाराज्येव भ्रष्टराज्यं भ्रष्टश्री लभते श्रियं शतबन्धु लभेत बन्धु धनभ्रष्टो धनं लभेत कीर्तिहीनो लभेत कीर्तिः प्रतिष्ठा च लभेत ध्रुवं सर्पमङ्गलकरं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत धर्ममुख्य स्वरूपम् नमस्तेस्तु महामाये श्रीबुद्धे सन्धानकरणारते महालक्ष्मी नमस्ते नमस्ते करुणाकुलासुरभयङ्करे सर्वपाप हरे देवी महालक्ष्मी नमस्ते सर्वज्ञ सर्ववरदे सर्वदुष्ट भयङ्करे सर्वदुःखहरे देवी महालक्ष्मी नमस्ते सिद्धिबुद्धि प्रदे देवी भुक्ति मुक्ति प्रदायिनी मन्त्रमुण्डे सदा देवी महालक्ष्मी नमस्ते अत्यन्त देवी आद्याशक्ति महेश्वरी योगदे देव सम्भूते महालक्ष्मी नमस्ते स्थूलसुकुमारूपे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमस्ते पद्मासन स्थिते देवी परब्रह्म स्वरूपिणी परमेश्वरी जगन्माता महालक्ष्मी नमस्ते चिदम्बर भर देवी नारायण कालवृत्ते जगतस्थिते जगन्माता महालक्ष्मी नमस्ते महालक्ष्मी।